ज्ञानर्सेन्द्रियाय इममुखे पुत्रमस्य विष एकभूमिराज स्मोस्माकं ब्राह्मणानाद्गुराज ओं भूर्भुवस्वः प्रपदे अवामति ओं वरुणाय नमो नमः ध्यायामि चिन्तयामि सकलोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि अपवित्रात्पवित्रो भा सर्वावस्थाङ्गतो विवा यस्मरेत् पुण्डरीकाक्षः सभायाभ्यन्तरस्तुति पुण्डरीकाक्षः पुनातु मामित्यनेन पवित्रतामस्तु हस्ते पुष्पाण्यादाय ततो भगवन्तं सुब्रह्मण्यस्वामिनं ध्यायेतः ओं महानमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं भूर्भुवस्वः वल्लीदेवसेना समन्विताय भगवन्तं श्री सुब्रह्मण्यस्वामिने नमो नमः ध्यायामि चिन्तयामि ध्यानार्थे आवाहनार्थे सकलोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि आवाहनान्ते अक्षदानं वा समर्पयामि अक्षदान्तेजः रम्यं सुशोभनं दिव्यं सर्वसौख्यं करं शुभम् आसनं च मया दत्तं गृहाण परमेश्वर आसनभावे अक्षदानं वा समर्पयामि अथ पाद्यम् ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तदिषु शिवतमा शिवं बभूवते धनुः शिवा शरव्याया तव तया नो रुद्रमृडय या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशं तमया गिरिशं ताभिचाकशीः या विशृङ्गिरिशं तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां दुर्वाहिगं सेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो देव्याभिषग अहेगश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेवागं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागं हेडहीमहे असौर्योपसर्पति नीलग्रीवो विलोहितः उदैनं गोपा ददृशं नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयाभिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्दमः प्रमुञ्च धन्वनस्त्वमुखयोरात्रियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवदत्य धनुष्ट्वकं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यन्तनः कपर्दिनो विशल्यो बाणवागं पुरा अनेशन्नस्येषव आभुरस्य निषङ्गतिः या देहे धर्मेष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधाय नागताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् प्रणक्तु विश्व
विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् श्रीशम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः। हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जराय श्रीमते पतीनां पतये नमो नमो बभ्रुषाय विद्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय पदानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतारौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नगीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः चतुर्भाय निषङ्गिणे स्त्रीणानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरते परिचरायारण्यानां पतये नमो नमः श्रिताभिभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नम उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमभ्यो धन्वारिभ्यश्च वो नमो नम आनन्दानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो
सेनापतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेरभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषवृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धये च नमो अग्र्याय च प्रथमाय च नमः आशवे चाचिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्ध्वाय चावस्वन्याय च नमः स्रोतस्याय च दिवेद्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुलताय च नमः शूराय चावभिन्वते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णेषवे चायुजिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः कात्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नात्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईत्र्याय च कप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च गुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्चाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाभ्याय च नमः षष्ट्याय च धेन्याय च नमः सिकत्याय च प्रवाह्याय च
नम हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काव्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पारं सव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोरप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च पर्णशक्याय च नमो पगुरबाणाय चाभिघ्नते च नमः आख्यते च प्रख्यते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मारोगो येषां किञ्चनामवत् या ते रुद्रशिवा तनूः शिवा विश्वा भेषजी शिवा रुद्रस्य भेषजीतया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयत्रीराय प्रभरामहे मतिम् यथा नः शमसत्रिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्मृति क्षयत्रीराय नमसा विधेवते यश्चञ्चयोश्च मधुराय जे पिता तदस्यामधवरुद्रं प्रणीतौ मानो महान्तमुतमानो अर्धकं मान उक्षन्तमुतमान उक्षितम् मानो वधेस्पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयत्रीराय सुम्रभस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यथा च नः शर्म यच्छद्विवर्हाः स्तुभिः श्रुतं गर्तसदं मृगं न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्व परिप्रेषस्य दुर्मतिरथायोः अवस्थिरा मखवध्यस्त्वनुष्वलीध्वस्तोकायतनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसानः आचर पिनाकं बिभ्रदागहि तिकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्य अस्मन्निव पन्तु ताः सहस्राणि सहस्रथा बाहुः
पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् देहाकुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्द्ररिक्षे भवादधि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथान् पथि रक्षय ऐरवृतायुधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशा रुद्राभितस्थिरे तेषाकुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेन्दरिक्षे ये विवियेषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विष्मायश्च नो तेष्टितं भोजं हे दधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात्